मारयामि। तो राक्षसः वदति रे बालक गृहं गच्छतु शयनं करोतु क्रीडां करोतु भोजनं करोतु। बालकः वदति अहं गृहं न गच्छामि अहं भवन्तं मारयामि। राक्षसः वदति गच्छतु गच्छतु अन्यथा खादामि अन्यथा किं करोमि। बालकः वदति रे गच्छतु भवान् किं मां खादति भवादृशः राक्षसः तारा जेवा तो राक्षसो मम कोशे अस्ति। कुत्र अस्ति? कोशे अस्ति। ले राक्षसः कोशे तो बालकः वदति मम कोशे अस्ति। राक्षसः वदति भवतः कोशे हा हा मम कोशे राक्षसः अस्ति। कः अस्ति? राक्षसः। दर्शयामि सु पूछे छे दर्शयामि जो छे जो छे दर्शयामि दर्शयामि। राक्षसः वदति हा हा दर्शयतु। बालकः बहु बुद्धिमान् बालकस्य कोशे दर्पणः अस्ति। किम् अस्ति? दर्पणः। એટલે बालकः दर्पणं निष्कासयति वदति पश्यतु। दर्पणे किं दृश्यते? मुखं। राक्षसः मुखं पश्यति ओहो मम नासिका समाना नासिका नेत्रं समानं श्रृंगं समानं दन्तः समानः। राक्षसः भयभीतः। એને કહે અરીસો જોયો હોય ના? રાક્ષસઃ ભયભીતઃ। રાક્ષસઃ ચિંતયતિ સત્યં એષઃ યમરાજસ્ય લઘુ અવતારઃ। તો રાક્ષસઃ સાક્ષાત પ્રણામં કરોતિ ગુરુદેવ ગુરુદેવ ક્ષમ્યતામ ક્ષમ્યતામ। બાલકઃ વદતિ હે ક્ષમ્યતામ ક્ષમ્યતામ ન એતત વનમ ત્યજતુ અન્યત્ર ગચ્છતુ। અન્યત્ર એટલે અન્યત્ર ગચ્છતુ અન્યથા। तो राक्षसः वदति अहम् अन्यत्र न गच्छामि अत्रैव निवसामि अन्यत्र न गच्छ अन्यत्र न गच्छति न अन्यत्र न गच्छामि न गच्छति न न गच्छामि। अस्तु अत्र कोशे कः अस्ति? राक्षसः। कोशे एकः राक्षसः अस्ति। द्वितीय कोशे भवन्तं पूरयामि। द्वितीय कोशे है ना। अरे बालकः नाटकं करोति चलो आगच्छतु वगडं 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 एवं एवं करोति। तो राक्षसः भयं अनुभवति नमस्कारं करोति पलायनं करोति। बालकः ग्रामं आगच्छति कोलाहलं करोति राक्षसः गतः राक्षसः गतः राक्षसः गतः। सर्वे ग्रामजनाः विश्वासं न कुर्वन्ति। ग्रामजनाः सर्वे वनं गच्छन्ति पश्यन्ति राक्षसः नास्ति राक्षसः गतः। सर्वे बहु प्रसन्नाः बालकस्य जय जयकारं कुर्वन्ति। कथा समाप्ता। कथायाः सारांशः कः अथवा शीर्षकं किम्? हाँ मुसीबत में पर बुद्धि से काम लेव जोइए। उत्तमं उत्तमं शोभनं तस्य बालकस्य कृते कर्ताडनं कुर्मः। संस्कृत भाषायां सुक्तिः अस्ति बुद्धिः यस्य बलं तस्य। गुजराती में पढ़े ने बल थी नहीं पण कर थी। अस्तु नमो नमः। नमो नमः। धन्यवादः। अधुना मम परम आदरणीयः नरेन्द्र भाई रावल महोदयः आगच्छति तस्य स्वागतं कुर्मः। नमो नमः। नमो नमः। अहम् एक प्रश्न प्रष्टुमिच्छामि। अधुना भवन्तः गृहे कोऽपि पत्रम् आगतवान् वा न? घर कोई टपाल बीजी आवी तमनो छला कोई एक पत्र बीजो प्रेषित करे हुए न? मम गृहे तो अनेकानि पत्राणि आगन्तवन्तः यथा मम मित्रस्य पुत्राः विवाह श्वः एव अस्ति सब पत्रं प्रेषितवान् आमंत्रण पत्रिका आगच्छतु मम गृहं। भवतः गृहे आगतवती आमंत्रण पत्रिका? कोपि कोई ना लग्न नथी आखा महीना मां हां कश्य हां आमंत्रण पत्रिका भी कोना लग्न नहीं अंकिता अंकितायाः विवाह भवति भविष्यति हम अंकितायाः उपरि किं लिखितवत? कोऽपि लेखनम् अस्ति उपरि भागे ओम गणेशाय नमः
पत्रिकाएं अस्ति गणेशाय नमः लिखतु गणेशः गणेशाय नमः अन्यम किम किम लिखितमस्ति वक्रतुंड महाकाय सूर्य हाँ ये श्लोक लिखेलो जन ना वक्रतुंड महाकाय सूर्य कोटि समा प्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु स पर आओ कहीं नमः नहीं साथे कहीं लिखेलो है कोई देव देव चामुंडाय नमः इति पश्यतु આવું કંકોત્રીમાં ખોટું ખોટું લખેલું છે ને આપણે શોધવું જાજુ એકસ્મિન આમંત્રણ પત્ર કેમ કેમ લખીતમ અસ્તિ ચામુંડા દેવી અસ્તિ સહ કેમ વતી ચામુંડાય નમઃ किम लिखितम अस्ति चामुंडा किंतु किम आवश्यकम अस्ति चामुंडा अय नमः चामुंडाय नमः अशुद्धम अस्ति किम अस्ति चलो द्वितीय किम लिखितम अस्ति चामुंडा शिवाय बीजू कहीं लिखेलु है कंकोत्री में कोई कंकोत्री में उमिया माता नमः लिखेलु छे करबुदा माता लिखेलु छे ये चाल कोई पण देवी नु नाम लखिए हाँ सरस्वती माता नमः चाल मात्रे नमः किम आवश्यकम अस्ति मातृ मात्रे नमः यथा चामुंडा चामुंडा अय नमः गणेश गणेशाय नमः गुरु वो अस्ति न गुरु तो गुरवे नमः गुरु तो गुरवे नमः तरहि बानु बानवे नमः किम भविष्यति ज्ञातम् चामुंडा चामुंडा अय मातृ मात्रे देवी देव्यै किं भविष्यति देव्यै नमः देवः देवाय नमः देवः चलो इंद्रः इंद्राय नमः इंद्रः इंद्राय नमः विष्णु विष्णुय नमः किम भविष्यति विष्णवे गुरु गुरुवे विष्णु विष्णवे नमः सरस्वती सरस्वत्यै देवी देवे सरस्वती सरस्वत्यै किम भविष्यति सरस्वत्यै अर्बुदा मातृ अर्बुदा मात्रे नमः अर्बुदा मातृ महागौरी मातृ महागौरी मात्रे नमः किं भविष्यति महागौरी मात्रे नमः शिवः शिवाय नमः किं भविष्यति शिवाय नमः तर्हि नमः इति प्रयोगे किं किं भविष्यति ज्ञातम् अव कंकुत्रिमो कोई खोटू छपावतो तो अपना सुधारवानु सत्यम यदि वा कोऽपि अशुद्धिं करोति तर्हि वयं किं करिष्यामः शुद्धिं करिष्यामः मम वयं संस्कृतं पठामः संस्कृतभाषायां नमः एतेन सह चतुर्थी विभक्त्याः प्रयोगः आवश्यक एतेन प्रकारे सम्यक् प्रयोगः कर्तुं शक्नुमः इति वदतु द्वितीयकार्यम् अहं कर्तुम् इच्छामि भवद्भिः सह
હમણાં તમે ઘણું બધું સંસ્કૃત શીખ્યા આજે તો બરાબર, તો સંસ્કૃત બોલતા આવડી ગયું? આવડ્યું કે નહીં? સર્વે જાણંતી સંસ્કૃત ભાષા સમ્યક પ્રકારે વક્તુમ જાણંતી, તર્હિ સંસ્કૃતે શ્લોક ગાન કર્તુમ અપિ શક્નુમઃ? શક્નુમઃ? શ્લોક રચના કર્તુમ શક્નુમઃ? કિમર્થમ ન? ચલો આજે આપણે ઘણા બધા શ્લોકો બનાવીએ. તમે એક શ્લોક ભણ્યા છો, સર્વે યા દેવી સર્વભૂતેષુ બુદ્ધિરૂપેણ સંસ્થિતા નમસ્તશ્ચૈ નમસ્તશ્ચૈ નમસ્તસ્તે નમો નમઃ. ખાલી અમે બુદ્ધિ શબ્દની જગ્યાએ જુદા જુદા શબ્દો બોલીએ તો કેટલા બધા શ્લોકો બનાવ? ચલો વિદ્યા શબ્દ બોલજો ને શ્લોક બનાવો. લક્ષ્મી દૃષ્ટિ દૃષ્ટિ સુધા માતૃ માત્ર આવી આવી કોઈ કોઈ શક્તિ શોધી કાઢો. ચલો શક્તિ રૂપેણ વિદ્યા કૃતિ સ્મૃતિ આવશ્યકમ અસ્તિ, તર્હિ સ્મૃતિ કેટલા શ્લોકો બનાવી દીધા તમે બધા? ઘણા બધા સરળ છે સંસ્કૃત. અને અદ્ય વયમ અનુભવામહ યત કે સંસ્કૃત ભાષા તો અતિ સરળા અસ્તી, યથા ગોપાલ ભ્રાતા સંસ્કૃત ભાષામાં એવો વાર્તા કથનમ કરોતી, અને વયમ સર્વે અનુભવામહ જ્ઞાતુમહ, બરાબર ને? બધાના અર્થની ખબર પડી ગઈ હતી, અનુવાદ કરવો પડ્યો તો. અતઃ એવ સરળા ભાષા અસ્તી, યદિ કોપી આગતવા ફ્રેન્ચ ભાષામાં વાર્તામાં કરોતી તરી વયમ જ્ઞાતુમ શક્નુમઃ ન શક્નુમઃ.
यदि वा अन्य कोऽपि मलयालम भाषायां वार्तां करोति तर्हि तथे अपि ज्ञातुं न शक्नुमः. आङ्ग्लभाषायां वार्तां कथयति तर्हि तर्हि अपि कदाचित् ज्ञातुं न शक्नुमः. किन्तु संस्कृतभाषायाः वार्ता अद्यैव वयं श्रुत्वा ज्ञातुं शक्नुमः. इत्यर्थ किं? संस्कृतभाषा अति सरला भाषा अस्ति. कीदृशी भाषा अस्ति? सरला भाषा अस्ति. अल वयम् अग्रे प्रयत्नं करिष्यामः, इदमेव प्रकारेण संस्कृतभाषायां क्रीडां करिष्यामः, इदमेव प्रकारेण संस्कृतभाषायां श्लोकरचनां करिष्यामः, गानं करिष्यामः, तथा च संस्कृतभाषां पठामः. तर्हि किं भविष्यति? संस्कृतभाषायाः किं लाभः भविष्यति जानन्ति? अतीव बुद्धिविकासं भवति, स्मृतिविकासमपि भवति, अस्माकं विकासम् अपि भवति संस्कृत. अनु वयं संस्कृत इत्युक्ते किं? संस्कृत सारुबणु. वयमपि संस्कृतजनाः भविष्यामः संस्कृतभाषां पठित्वा. अतः सर्वे संस्कृतभाषायां सम्यक् प्रकारे पठनं करिष्यति. नमो नमः.